सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने साहस्रसंख्ययुद्धधारिणे मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकरणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं देवविलयसुपूजितं विप्रहिष्टुतं भावनमुक्तिकोविदं डाम्बृगदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं जानघनं त्वगम्यं त्रैलोक्यपूजं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकरणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्राकाशितं येन च भूर्भुवस्व पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति अक्षारनसीथसंहाय योगिनो योगजुषं च संहाय पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्यादिह मर्त्यलोके यत्कलकालाद्यमनधिरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कलकल्पक्षयकरणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षप्रयुलय प्रगल्भं यस्मिन् जगत्संहरत्यखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतश्च विष्णो आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मतरायोगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने
सहस्रयोगोद्भवभावभागिने साहस्रसंख्ययुद्धधारिणे यं मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं देवविलयसुपूजितं विप्रहिष्टुतं भावनमुक्तिकोविदं डाम्बरिगदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं जानघनं त्वगम्यं त्रैलोक्यपूजं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्राकाशितं येन च भूर्भुवस्व पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति अक्षारनसीथसंहाय योगिनो योगजुषं च संहाय पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्यादिहमर्त्यलोके यत्कलकालाद्यमनधिरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कलकल्पक्षयकरणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षप्रयुलयप्रगल्भं यस्मिन् जगत्संहरत्यखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतश्च विष्णो आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मतरायोगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने
साहस्रसंख्ययुद्धधारिणे यं मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं दैवविलयसुपूजितं विप्रहिष्टुतं भावनमुक्तिकोविदं डाङ्ग्रिगदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं जानघनं त्वगम्यं त्रैलोक्यपूजं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत् सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्राकाशितं येन च भूर्भुवस्व पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति अक्षारनसीथसंहाय योगिनो योगजुषं च संहाय पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं सर्वजनैश्च पूजितं ज्योतिश्च कुर्यादिहमर्त्यलोके यत्कलकालाद्यमनधिरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कलकल्पक्षयकरणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षप्रयुलय प्रगल्भं यस्मिन् जगत्संहरत्यखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतश्च विष्णो आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मतरायोगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्वावेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने साहस्रसंख्ययुद्धधारिणे
तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं देवविलयसुपूजितं विप्रहिष्टुतं भावनमुक्तिकोविदं डाम्बरिगदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं जानघनन्त्वगम्यं त्रैलोक्यपूजं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं व्याधिविनाशदक्षं यदृग्यजुःसामसु सम्प्रगीतं प्राकाशितं येन च भूर्भुवस्व पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति अक्षारनसीथसंहाय योगिनो योगजुषं च संहाय पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं सर्वजनैश्च पूजितं ज्योतिष्य कुर्यादिहमर्त्यलोके यत्कलकालाद्यमनधिरूपं पुनातु मां तत्सवितुर्वरेण्यं यं मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानां यत्कलकल्पक्षयकरणं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षप्रयुलयप्रगल्भं यस्मिन् जगत्संहरत्यखिलं च पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतस्य विष्णो आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मतरायोगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्वावेद्यं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने साहस्रसंख्ययुद्धधारिणे मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यं
प्रविश्य कुर्यादिह मर्त्यलोके यत्कलकालाद्यमनधिरूपं पुनातु मं तत्सवितुर्वरेण्यं यं मण्डलं विष्णुचतुर्मुखाख्यं यदक्षरं पापहरं जनानं यत्कलकल्पक्षयकरणं च पुनातु मं तत्सवितुर्वरेण्यं यन्मण्डलं विश्वसृजं प्रसिद्धम् उत्पत्तिरक्षप्रयुलय प्रगल्भं यस्मिन् जगत्संहरत्यखिलं च पुनातु मं तत्सवितुर्वरेण्यं यन्मण्डलं सर्वगतश्च विष्णो आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मतरायोगपथानुगम्यं पुनातु मं तत्सवितुर्वरेण्यं यन्मण्डलं वेदविदुपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेद्यं प्रणमामि सूर्यं पुनातु मं तत्सवितुर्वरेण्यं सूर्यमण्डलसुस्तोत्रं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीभविष्योत्तरपुराणे श्रीकृष्णार्जुनसंवादे सूर्यमण्डलस्तोत्रम् नमोऽस्तु सूर्याय सहस्ररश्मये सहस्रशाखान्वितसम्भवात्मने सहस्रयोगोद्भवभावभागिने साहस्रसंख्ययुद्धधारिणे मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकरणं च पुनातु मं तत्सवितुर्वरेण्यं यं
प्रसिद्धम् उत्पत्तिरक्षप्रयुलय प्रगल्भम् यस्मिन् जगत्संहरत्यखिलं च पुनातुमं तत्सवितुर्वरेण्यम् यन्मण्डलं सर्वगतश्च विष्णो आत्मा परं धाम विशुद्धतत्त्वम् सूक्ष्मतरायोगपथानुगम्यं पुनातुमं तत्सवितुर्वरेण्यम् यन्मण्डलं वेदविदुपगीतं यद्योगिनां योगपथानुगम्यम्